गुणानां छन्दसामपि मंगलानां च कर्तारं वन्दे वाणी विनायकौ नमः सभाभ्यां सभापतिभ्यश्च। अर्थवत् धातुः प्रत्ययः प्रातिपदिकं सूत्रम् आदाय किञ्चित् विचारः क्रियते। तत्र चतुष्पदात्मकं सूत्रं वर्तते। अर्थवत् इति प्रथमान्तं, धातुः इत्यस्य प्रथमान्तं, अप्रत्यय इत्यस्य प्रथमान्तं, प्रातिपदिकम् इत्यस्य प्रथमान्तं। तत्र प्रथमम् अर्थवत् इत्यस्य स्थितिः कथं भवति चेत् अर्थः अस्य अस्ति इत्यस्मिन् विग्रहे तदस्यास्य मतु अनेन सूत्रेण मतु प्रत्ययः क्रियते। तत्र मत् इति शेषो भवति। मकारस्य स्थाने मातुधायास्य मतुर्वयमादिभ्यः अनेन सूत्रेण वकारादेशे अर्थवत् इति भवति। अत्र अर्थवत् इति नपुंसकलिङ्गं वर्तते। अतः अत्र सुप्रत्ययः आगच्छति तस्य स्थाने तस्य लोपो भवति समूहनपुंसकातनेन। तर्हि अर्थवत् इति भवति। अस्य अर्थः भवति वृत्तिमत्वम् अर्थवत्वम्। मने क्यों यस्सुतम ये कथन मात्रनो तसबोधन विग्रह अस्ति अर्थः अस्ति अस्य विग्रह तर्हि अर्थ शब्दात् प्रथमान्तात् ततो प्रत्यय कस्मिन् अर्थे अस्य अस्ति इत्यस्य षष्ठ्यर्थः तर्हि अर्थ मतु विभक्तिर्लोपः तरी षष्ठ्यर्थः अत्र कहाँ वृत्ति तरी संबंधे मधुवर्थे वृत्ति संबंधे अर्थस्य प्रकृत्य निरूपितत्वेन तस्मात् अर्थवत् इत्यस्य अर्थः जाता अर्थ वृत्ति इति जाता। तो अर्थ निरूपिता वृत्ति अर्थवत् इत्युक्तः तरी वृत्तिमत्वम् इति कथमात् या वृत्तिमान इति कथमान अर्थ निरूपिता वृत्ति आश्रय से भवते यदि अस्मिन् अर्थे स्यात् तदा प्रतीति स्यात् अर्थ निरूपित वृत्ति तर्हि कथमुच्यते यश्च वृत्तिवान् स एव अर्थवान् तस्यैव प्रातिपदिकं संज्ञायते। भगवान बोलते अर्थनिरूपिता वृत्तिः इत्यर्थः आश्रयान्तस्य प्रतीतिः एकार्थभावनेन एवं च तत्र अर्थनिरूपिता या वृत्तिः सा शब्दनिरूपिता या वृत्तिः सा अर्थेनैव निरूपिता भवति। अर्थेतर केनचित् निरूपिता भवति। एकार्थी भाव अर्थोनिरूपितान्ते काचित् भिन्ना शक्तिया तया च शक्त्या अत्र आश्रय स्यात् अन्यथा आश्रय से प्रतीति न स्यात् शब्द मर्यादे अतः वृत्तिमत् इत्याह तस्मात् उच्यते वृत्तिमत्वम् अर्थवत्वम् इति वक्तव्यम्। कथं तत्र आश्रय से प्रतीति तदा वक्तव्यम् एकान्ती भाव अतिरिक्ता शक्ति धातु इति न धातु इति अधातु अप्रत्यय इति न प्रत्यय इति अप्रत्यय। अत्र अप्रत्यय से आवृत्ति क्रियते तर्हि अप्रत्यय इति भवति। यच्च आवृत्त अप्रत्यय वर्तते तत्र तदन्तर्भिक्रियते तर्हि सूत्रस्य अर्थः भवति धातुभिन्नं प्रत्ययभिन्नं प्रत्ययान्त भिन्नम् अथवा शब्दस्वरूपं प्रातिपदिकं संज्ञं स्यात्। तर्हि अत्र ये अविपन्न निर्धारित शब्दाः सन्ति तेषां ते अस्य उदाहरणानि सन्ति। तत्र जिज्ञासा भवति यदि सूत्रे अर्थवत् इति पदं न दीयते तर्हि का समस्या। तत्र उच्यते यदि सूत्रे अर्थवत् इति पदं न दीयते तर्हि धनं वदम् इत्यादौ अकारस्य अकारस्य नकारस्य अकारस्य इत्यादीनां प्रत्येकवर्णस्य संज्ञा प्रातिपदिकसंज्ञा भविष्यति। तेन प्रत्यय अकारात् अकारात् इत्यादि प्रत्येक वर्णात् उत्पत्तिः भवति। अतः समस्या वर्तते। अतएव अर्थवत् पदस्य अर्थवत् पदं सूत्रे क्रियते। अनेन कथं भार्यते अत्र ये प्रदत्तं तर्हि अर्थवत् प्रदत्तं तर्हि अर्थवत्वं नाम वृत्तिमत्वम् अर्थवत्वं तर्हि अत्र नकारे प्रत्येकवर्णे
वृत्तिमत्वं नास्ति अपितु यतो हि नियमावत्ते समुदायो हि अर्थवान् तस्यैकदेशः अनर्थकः तर्हि अनम् इति समुदाय एव वृत्तिमत्वं वर्तते न तु धकारे अकारे इति प्रत्येकवर्णे प्रत्येकं वर्णः वृत्तिमान् नास्ति न। समुदायः एव वर्तमानः तस्यैकदेशः तमेव गृहीत्वा तत्र समुदायो वर्तमानः इति व्यवहारः क्रियते तत्र प्रत्येकस्य वर्णस्य प्रत्येकं वर्णस्य प्रत्येकस्य नहीं प्रत्येकं वर्णस्य यदि वैयाकरणः वदिष्यति तर्हि का गतिः प्रतिवर्णं प्रातिपदिकसंज्ञं स्यात् प्रतिवर्णं प्रातिपदिकसंज्ञा मा प्रातिपदिकं स्यात् अर्थवत्ताः नास्ति स्वादित्वत्ति स्यात् तथा स्वादित्वत्ति यदि का समुदायस्य प्रातिपदिकसंज्ञा भवति समुदायस्य प्रातिपदिकसंज्ञा प्रतिवर्णात् नकार लोपः अच्छा अकारादेशो तस्य विसर्गः भवति तर्हि तेषां मध्ये स्वर्णः भवति प्रश्नः न ज्ञातः अवयवेभ्यः विभक्तिः स्यात् समुदायात् विभक्तिः स्यात् तर्हि समुदायात् विभक्तिः आदौ आगच्छति वा अवयवात् विभक्तिः आदौ स्यात् इति विचारः आदौ यदि सब अवयवात् विभक्ति अंतरंगत्वात् आदौ स्यात् समुदायोत्तर विभक्ति पश्चात् स्यात् बहिरंगत्वेन तदा सुबोधात्मकात्मकयोः इति सूत्रेण अवयवेभ्यः समागतस्याः विभक्तेः लोपस्यात् तस्मात् अर्थवत् पदाभावेपि तत्र विभक्ति श्रवणापत्तिः दोषः नास्ति तस्मात् अर्थवत् पदमिति व्यर्थम् इत्यस्य प्रश्नः अतः दूषणान्तरं देयम् अन्यत् दूषणं देयम् अतः नलोपाधि भवति नकारस्य लोपः भवति कुत्र धनम् इत्यत्र धनम् इत्यत्र धनम् इत्यत्र तत्र न लोपः स्यात् न लोपः स्यात् तत्र तत्र न लोपः स्यात् इदमपि तत्र नलोपादि दोषः अस्ति इति कृत्वा समाधानं बालमनोरमायां तदेव वर्तते बालमनोरमायां इदमेव अस्ति परन्तु मनोरमायां तु तत्र तत्र किन्तु न लोपः स्यात् तर्हि बालः न लोपः न स्यात् अग्रे यदि सूत्रे अधातु इति पदं न दीयते तर्हि का समस्या तत्र उच्यते तत्र अधातु पदं न दीयते तदा काचति समस्या न वर्तते काचति यदि अधातु इति पदं न दीयते तदा काचति इति तर्हि उच्यते तत्र उच्यते यदि अधातु इति पदं न दीयते तर्हि अहन् इत्यत्र नकारस्य लोपः स्यात् यतोहि तत्र अहन् इति धातु वर्तते तस्यापि प्रातिपदिक संज्ञा स्यात् तर्हि तत्र सुबपवादः किन्तु भविष्यति स्थित् प्रत्ययः भवति सप् भवति तस्य लुप् भवति तर्हि अति इत्यत्र विकारस्य अन्येन लोपः भवति तर्हि अहं त इति भवति तकारस्य संज्ञापि लोपः भवति तर्हि तत्र अहन् इति भवति तत्र अहम् इति प्रातिपदिकं वर्तते हन् प्रातिपदिकं वर्तते हानि संज्ञा आसीत् तद अहं चित्राणि भवति तमादाय नकारस्य लोपः स्यात् नकारस्य लोपः स्यात् अतः अत्र अधातु इति पदम् अवश्यमेव देयम् अत्र च उच्यते यदि अत्र कश्चित् वदति पुनः अहम् इत्यत्र यत् यदि सर्वेषां धातु स्यात् तर्हि धातु संज्ञा व्यर्था स्यात् तत्र सनादिता स्वातन्त्र्यमेव तर्हि भवति स्वातिकाय हाँ किन्तु तत्र सनादिता अथवा तत्तु
स्वादिष्ट कार्यकायम आचरके सन के सन के काम में चित्र इडी पदे में इडी का विग्रह इडी च विग्रह तरी तत्व सनातनता था वारे धातु सूत्रेण विधीयमाना धातुन्या व्यक्ता है अतएव संतोष यदि अनित्यत्र प्राथमिक संज्ञा स्यात् तदा धातु संज्ञायां तत्र एतदतिरिक्तम स्थानं कुत्र स्यात् कुत्र सावकाशी अवकाशभूता इदं स्यात् धातु संज्ञा अतएव अत्र पुनः तस्य ज्ञासा वर्तते प्रत्यांतत्वेनैव प्रातिनिधिक संज्ञास्य भवत् धातु संज्ञा व्यर्था न धातु संज्ञाया पूर्व विवाद उत्पत्ति प्राथमिक संज्ञाया पूर्व नलोपम तरी असति विरोधी वयो संज्ञो अत्र समावेश फलस्य सत्व व्यर्था अत्र अत्र नलोप कुत्रचित् नलोपाः धातु संज्ञा चेतना भवति क्या किन्तु अत्र धातु संज्ञा है फलम विवाद उत्पत्ति प्राथमिक संज्ञा है कि फलम नलोपम तस्मात् तत्र अविरोधः यथा सर्वनाम संज्ञा प्राथमिक संज्ञा एकस्य भवति तदवदता स्त्री शब्दः अस्ति कोई प्रत्यान्त तस्मात् सस्प्रत्यय अधिष्ठान वानेरे को बलो इति अतः अत्र धातुत्वम् अस्ति अतः येनादेशः अतः धातु संज्ञा चलिता अतः वाने धातु तदा तदवदेव तदवदेव श्री श्रीयो श्रेया और धातु संज्ञा वा अतः वाणी से धातुक संज्ञा वा सिद्ध विभक्ति धातु संज्ञा तदोदत्रा एकमेव तत्र धातु इति पदं नदीते तथापि अनित्यं नकारोपपत्ति दोषः नास्ति यतोहि अत्र प्रत्यांतत्वेनैव प्रातिनिधिक संज्ञायां बाधनं भवति यतोहि अत्र आनिति प्रत्यांत आम् तथा प्रत्ययलक्षणं क्रियते प्रत्ययलक्षणं नास्ति चेत् प्रत्यान् समुदायः भवति इति अनिति समुदायः अतः तत्र प्रातिनिधिक संज्ञा न भविष्यति अतः धातुः पदस्य आवश्यकता नास्ति तत्र उच्यते नास्ति भो अत्र प्रत्ययलक्षणं न भवति यतोहि अत्र प्रत्यय पूर्वं यद् हानि यदा हानि उद्देशमस्तायं वर्तते हानि केवलं तदैव तस्य प्रातिनिधिक संज्ञा भवति अतः तद् यत् प्रातिनिधिकत्वं वर्तते तदैव हानि तत्र आरोप्यते ते अत्र प्रत्ययलक्षणस्य अत्र प्रत्ययलक्षणं न कर्तुं शक्यते अतः अत्र प्रातिनिधिक संज्ञा भवति एव तत्र अहनवृत्ति प्रातिनिधिकत्वम् अहनित्यत्र आरोप्य लोपः प्राप्तः अहनित्य समुदायस्य प्रातिनिधिक संज्ञा अपेक्षिता नास्ति यदि अहनित्य समुदायस्य प्रातिनिधिक संज्ञा अपेक्षिता स्यात् तदा प्रत्यान्तिनिषेधः स्यात् तदा तस्य चर्चैव नास्ति कारकारणस्य चर्चा यदा अप्रत्ययः अधातुः तत्र अधातुस्य आवश्यकता नास्ति पुनः तत्र उच्यते नास्ति अधातुस्य आवश्यकता वर्तते यतोहि अत्र हानिवृत्तिः या अत्र कार्यकालपक्षः स्वीक्रियते तर्हि अत्र यत् प्रत्ययलक्षणं प्रत्यय यदा भवति प्रत्यान् यदा कार्यं तदा संज्ञा तर्हि अहम् इत्यस्य प्रातिनिधिक संज्ञा भवति इदानीं दृष्टमेव तर्हि अत्र तु प्रत्ययः भवति एव आम् तत्र तु प्रत्ययः भवति एव तर्हि तत्र उच्यते यदि एवं चेत् तर्हि हे राजन् इत्यत्रापि स्वप्रत्ययस्य प्रत्ययलक्षणं कृत्वा तत्रापि लोपस्य वारणं भवत्येव तर्हि तत्र निषेधकरणाय न विसम्बुद्ध्येति सूत्रं व्यर्थं भवति अतः तदेव व्यर्थं ज्ञापयति प्रत्यांत प्रयोगासम् आश्रित्य प्रत्ययलक्षणं प्रत्ययलक्षणं
ज्ञान तदादित ज्ञान प्रमाण प्रत्यायित विशेषा न आदि देश तरी बघा बालविज्ञानानंतर प्रत्यय लक्षणमात्र प्रत्यांतरियापासून न प्रवर्तते. अतएव शाबाश तर्हि अत्र प्रत्ययलक्षणमाश्रित्य प्रत्यांतरियापासून न प्रवर्तते तत्र. तत्रापि तत्रापि प्रत्ययलक्षणमाश्रित्य प्रत्यांतरियापासून न प्रवर्तते. तर्हि अधातु इति मन्यते चेत् अनित्यस्पादिसंज्ञा भवत्येव. तर्हि प्रातिसंज्ञा भवति चेत् तत्र नल्ललोपापत्ये अस्ति एव. अतः अधातुपदम् अवश्यमेव दातव्यम्. पुनः जिज्ञासा भवति सूत्रे अप्रत्ययपदं किमर्थं? तत्र उच्यते हरिषु करुषु इत्यादौ सुक्षिपो प्रातिसंज्ञा स्यात्. तदर्थं तत्र अप्रत्ययपदं दीयते. यदि अथवा तत्र सुक्षिपो अपि प्रातिसंज्ञा स्यात् तर्हि तत्रापि सुरुत्पत्तिः स्यात्. अथ च अग्रे प्रत्यांत बिन्दुः पदं दीयते. प्रत्यांत तर्हि तत्र उच्यते हरिः इत्यादि प्रतिपत्ति समुदायो अपि भवति. तत्र अप्रत्ययेन स्यात्. हरिषु करोषि हरिषु इत्यत्र सु इत्यस्य प्रातिसंज्ञा स्यात् इति सात् इति निर्देशात्. सात् इति ज्ञापकात् किं भवति? तत्र प्रत्ययस्य प्रातिसंज्ञा एव न भवति. तत्र सात् निर्देशस्य उत्पादनं क्रियते. सात् इति निर्देशः क्वास्ति सात् निर्देशः अग्निसात् तु लक्ष्यः सात् पदार्थः. तर्हि अत्र का कथं तत्र सात् पदार्थयोः सूत्रस्य अर्थः सात् पदार्थयोः एवं सात् प्रत्ययस्य एवं पदार्थयोः सकारस्य मूर्धन्यादेशः. अनेन पदस्य आद्यमेव सकारः एवं साते हि यः सकारः सस्य सकारस्य मूर्धन्यादेशो न भवति इति तस्य. परन्तु अत्र इति प्रत्ययस्यापि प्रातिसंज्ञा स्यात्. तर्हि पदार्थनित्यमेव प्रसिद्धं स्यात्. सात् व्यर्थं स्यात्. कथं पदादेव पदार्थ सात् इत्यस्य प्रातिसंज्ञायां सु उत्पत्तिः स्यात्. अयादिलोके सात् इति पदं स्यात्. माने सात् प्रत्ययस्यापि प्रातिपदिक संज्ञा स्यात्. तर्हि तस्मात् तेभ्यः विभक्तिः आगच्छेत्. तस्मात् सात् इति प्रत्ययः पदसंज्ञकः स्यात्. तर्हि पदाद्यत्वेन निषेधः सिद्धः. सूत्रे सात्विग्रहणं व्यर्थं सत्यापयस्य प्रत्ययस्य प्रातिसंज्ञा न भविष्यति. अतः निषेधो व्यर्थः. ये बोल तत्र विभक्तिः तत्र विभक्तिरेव न प्राप्ता. तत्र एकत्वस्य प्रतीतेः एकत्वादिसंख्यायाः कारकस्य प्रतीतेरभावात् विभक्तिः न प्राप्ता. तस्मात् मध्ये प्रकाशः खंडने तात्पर्य अन्यथा अभ्यासः कथम्? एकायं छात्रः वारं वारं तमेव रटित्वा वदति. अनेन कस्य लाभः? अतः सर्वे वदन्ति यत् किञ्चित् संस्मृत्य बुद्ध्वा च विषयः कः? स्वरितेन अधिकारः. स्वरितेन सा ऐसे सूत्र लाओ. स्वरितेन अधिकारः रामरत्नमहं वन्दे चित्रकूटपतिं हरिं कौसल्यासक्तिसम्भूतं जानकीकण्ठभूषणम्. अत्र सभायां समुपस्थिताः पूज्याः गुरुवर्याः प्रणम्यन्ते. अथ च सर्वान् साधवः छात्राः सर्वे साधवः छात्राः यथा योग्यं प्रणम्य अहं तानि यथा योग्यं तान् आ गया पता नहीं कहां से उपस्थितान सर्वान अहम प्रणम्य. उपस्थितान् सर्वान् अहं प्रणम्य. सुरितेन अधिकारः इति सूत्रविषये किञ्चित् वच्मि.
स्वरितेनाधिकारः इति सूत्रविषये किञ्चित् वचामि। द्विपदात्मकम् इदं सूत्रं। स्वरितेन इति तृतीयान्तं पदम्, अधिकारः इति प्रथमान्तं पदम्। स्वरितेन इत्यत्र इत्थं भूतलक्षणे इति सूत्रात् तृतीया समागतः। इत्थं भूतलक्षणे। अस्य सूत्रस्य अर्थः कञ्चित् प्रकारं प्राप्तस्य लक्षणे तृतीया स्यात्। तृतीया स्यात्। इत्थं प्रकारः कञ्चित् प्रकारः प्रकारतां प्राप्तः यः सः इत्थं प्राप्त कर्तव्य प्रत्ययार्थ प्रकारार्थे तत्र बहु प्रत्ययार्थ तो प्रकारार्थे प्रकारवचने इदं शब्दार्थस्य प्रकारे परन्तु प्रकृत्यर्थ को प्रकृत्यर्थ इदमर्थत्वेन विवक्षितः कश्चित् पदार्थः आगमिष्यति। उदाहरणे यः कश्चित् पदार्थः वर्तते स एव पदार्थः इदमर्थः इदं शब्देन विवक्षितः। यतो हि बहूनि लक्षणानि सन्ति कस्य कस्य नामग्रहणकार्यम्, अतएव इदम् इति दत्तं। तर्हि यः कश्चित् मूल लक्ष्ये प्रकारतां प्राप्तः अतस्य प्रकारतां प्राप्तस्य लक्षणं तत्र तृतीया स्यात्। ज्ञानम् तस्मिन् तस्मात् तृतीया स्यात् इति सूत्रम्। अस्य सूत्रस्य उदाहरणं वर्तते जटाभिस्तापसः इत्यत्र कञ्चित् प्रकारः तापसत्व प्रकारः। तापसत्वम् अत्र प्रकार इदं पदेन किं क्रियते? सः तापसत्वं प्रकारः सत्वरूप प्रकारतां प्राप्तः कः? तापसः। तस्य लक्षणं जटा कञ्चित् प्रकारः तापसः कञ्चित् प्रकारः प्राप्तः तापसः इति। पदार्थ को स्थित होना चाहिए। पदार्थ यदि साफ रहेगा तभी पढ़ने का महत्व है। तस्य लक्षणः जटा इति अतः तस्य लक्षणं जटा इति अतः जटा शब्दात् तृतीया भवति। यतः लक्षणस्य लक्षणं वर्तते ज्ञानजनक ज्ञानविषयत्वं लक्षणत्वं। ज्ञानविषयत्वं लक्षणत्वं। तर्हि ज्ञान तापसत्व प्रकारक तापसज्ञान ज्ञान तज्जनक ज्ञानं जटा जटा विषय ज्ञानं तद्विषयत्वं जटायां वर्तते, अतः तत्र तृतीया भवति। अतः जटाभिस्तापसत् सिद्ध्यति। तद्वत् प्रकृतस्थले स्वरितेन इत्यत्र कञ्चित् प्रकारः अधिकारत्व प्रकारः कञ्चित् प्रकारः प्राप्तः अधिकारः इति। तल्लक्षणं स्वरितत्व माने अधिकारत्व इति प्रकारः तत् विशिष्टः अधिकार प्रकारतां प्राप्तः अधिकार तस्य लक्षणं स्वरित इति। अतः स्वरित शब्दात् तृतीया भवति अतः स्वरित शब्दात् तृतीया व्यक्ति भवति यथा स्वरितेन इति सिद्ध्यति। अतएव वृत्ति अतएव वृत्तौ उक्तं स्वरतत्व विशिष्टः शब्दः अधिकारत्वं बोध्यः। स्वरतत्वयुक्तं सद्यं शब्दस्वरूपम् अधिकारं बोध्यम् शब्दः अधिकारः। अत्र स्वरितत्वं नाम किम् इति चेदुच्यते अज्झल उभय वृत्ति दोष विशेषः स्वरितत्वः न तु समाहारः। दोष विशेषः स्वरितः न तु समाहारः स्वरितः इत्यत्र यः स्वरितः सा नास्ति। अधिकारो नाम किम् उत्तरोत्तर विनियोगः इत्युक्ते सम्बन्धः। अत्र जिज्ञासा भवति स्वरितत्व कियत् दूरपर्यन्तं स्वरितत्वयुक्तं शब्दम् अधिक्रियते। तत्र व्याख्यानादेव ज्ञायते
व्याख्यानात् ज्ञायते यथा अंगस्य इत्यस्य अधिकारः सप्तम अध्याय परिसमाप्ते गच्छति न तु पराग न तु प्राग अभ्यास विकारेभ्यः इत्यत्र व्याख्यानात् सर्वं अस्य सूत्र अस्मिन् सूत्रे अपरो पक्षः अपि अस्ति कः यत् स्वरिते इति सप्तम्यन्तं पदं न इति अव्ययपदम् अधिकारः इति प्रथमान्तं पदं स्वरिते न अव्यय अतः तदा सूत्रस्य अर्थः भवति स्वरिते दृष्टे सति अधिकारः न अर्थात् अधिकारः निवृत्त्यर्थः निवर्तते अधिकारः निवर्तते एतादृशे एतादृशे व्याख्याने यथा अंगस्य यथा इको यडचि इत्यत्र अचि स्वरिते दृष्टे इदं परिभाषा अत्र स्वरिते दृष्टे निवर्तते अधिकार इत्यस्य निवर्तनम् इति तो उदाहरणं अग्रे निवर्तते न निवर्तते से निवर्तते अतः एतादृशे अग्रे अग्रे आगच्छति अतः एतादृशे व्याख्यानेपि कः स्वरितः अधिकारार्थः कस्य निवृत्त्यर्थकः कथं ज्ञायते तर्हि उक्तं व्याख्यानादेव ज्ञायते अन्तः इति आगच्छति कुत्र मृत्युञ्जात् परः तत्र आदि इति न आगच्छति तत्र सरितः इति इदं सूत्रं तथा अस्ति निषेधति मम अधिकारः न भवति न भवति प्राप्तो सत्यं निषेधः किं तत्र अधिकारः भवति इति किं प्राप्तं सिद्धान्तपक्षस्य इदं सूत्रमेव तत्र ज्ञापनं भवति इदं पदम् अनुवर्तते अधिकारस्य पदस्य अधिकारो भवति इदमेव सूत्रं ज्ञापनं सिद्धान्तपक्षः इदानीं स्वरिते दृष्टे सति अधिकारः भवति इति निषेधः यथा विदित्यो आद्यन्तौ प्रकृत अन्तेपि स्वरितः तं दृष्ट्वा आदि इत्यस्य अधिकारः न भवति यस्य स्वरितत्वं तस्य अधिकारः भवति फलितार्थेन मने आदित्यौ प्रकृतौ तत्र आदिपदम् अन्तश्च पदं तत्र अन्ते स्वरितत्वं विद्यते स्वरिते दृष्टे सति तत्र आदेः अधिकारो न भवति अपि तु अन्तस्यैव अधिकारो तो अधिकारो न भवति इत्यस्य फलितार्थं यत्र स्वरितत्वं तस्य अधिकारो भवति मन्यम् अस्ति तथा स्वरिते दृष्टे अधिकारो न भवति कस्य अत्र अधिकारो नाम अनुवृत्ति सर्वस्यापि अनुवृत्ति प्राप्ता अन्तस्यापि अनुवृत्ति प्राप्ता आदिपदस्यापि अनुवृत्ति किन्तु अन्ते स्वरितत्वम् आदौ नास्ति अतः स्वरिते दृष्टे सति आदि निवर्तते आदि इत्यस्य अधिकारः अनुवृत्तिः निवर्तते किन्तु यत्र स्वरितत्वम् अस्ति तस्य अनुवृत्तिः भवति तत्र निवृत्तौ तात्पर्यं तत्र न भवति इत्यस्मिन् अर्थे निवृत्ते प्राधान्यं तो निवृत्तौ तात्पर्यं निषेधः तत्र तात्पर्यं असतु विधिः फलितार्थतया फलिता एतस्य अनुवृत्ति फलिता इति लक्षणं समाप्तं स्वरिते दृष्टे सति नाम जैसे आप इनको देख के भाग सकते जिनको देखो भाग सकते तो हमें पूछना पड़ेगा कि भागा क्यों इसको देखते ही तो इसमें एक ऐसा गुण था कि देखने पर आदमी भाग सकता तो अंत में स्वरित था स्वरित को जैसे आदि ने देखा तो आगे आदि निवृत्त हो उत्तर जाने के लिए जो प्राप्त उत्तर प्रवृत्ति थी उत्तर में जो प्राप्त प्रवृत्ति थी वो निवृत्त हो इसकी निवृत्ति नहीं क्योंकि इसने आगे किसी को स्वरित नहीं दी इसमें स्वयं स्वरित है तो एतस्य निवृत्ति नास्ति तो आदे इत्यस्य निवृत्ति अन्तः इत्यस्य प्रवृत्ति इति फलः प्राप्तौ सत्याम् इत्यस्य तात्पर्यं नास्ति केनापि अधिकारः अधिकारः इत्यस्य अर्थः उत्तरोत्तरं विनियोगः तर्हि आदिपदे उत्तरोत्तरं विनियोगः
अन्ते उत्तरोत्तरं विनियोगः कत्र कुत्र विनियोगस्य निवृत्तिः कुत्र विनियोगस्य तदर्थं परिभाषा तर्हि एतादृशे व्याख्यानेऽपि कः स्वरितः अधिकारार्थः कः निवृत्त्यर्थः इति तत्रैव फलति तदेव निवृत्त्यर्थः कः अधिकारः विनियोगार्थः इत्यत्र व्याख्यानादेव ज्ञायते। तर्हि तस्मात् सिद्धान्तः तदेव कश्चित् शङ्कते यत् यदि अधिकार विषये व्याख्यानमेव शरणं भवति तर्हि व्याख्यानादेव ज्ञायतां व्याख्यानादेव ज्ञायतां कस्य पदस्य अनुवृत्तिः भवति कस्य पदस्य अनुवृत्तिः न भवति तर्हि किम् अनेन सूत्रं तर्हि उच्यते अर्थान्तर संग्रहाय इदं सूत्रम् संग्रहाय इदं सूत्रम् अर्थात् अधिकं कार्यं करोति इति तर्हि उच्यते अधिकः कारः इति अधिकारः अर्थात् अधिकं कार्यं इति अर्थान्तरस्य संग्रहः तथा च गौडेऽपि यत्र स्वरितत्वं तर्हि तथा च गौडशास्त्रेऽपि गौड तथा च गौडेऽपि शास्त्रस्य प्रवृत्तिः भवति यथा अपादानाधिकरणादौ इत्यत्र अधिकरण इत्यत्र गंगायां घोषः इत्यत्र आरोपितम् अधिकरणं वर्तते मुख्य आरोपितम् अधिकरणं वर्तते अतः तत्र सप्तमी न भवति किन्तु तत्र सप्तमी अधिकरणे इत्यनेन सूत्राधिकरणे स्वरितत्वपाठः क्रियते अतः तत्र गौडमुख्यन्यायः अयं न्यायः न प्रवर्तते अतः मुख्य विभक्ति प्राप्ता ततोप्यधिकाधिकरणं तेन गंगायां घोषः इत्यत्र सप्तमी भवति अस्य सूत्रस्य अतः अयम् अपरः अपि फलमपि वर्तते अपरमपि फलं वर्तते अधिकः कारः कृतिः अर्थात् विधिः इत्यर्थः अधिकः कारः कृतिः विधिः इत्यर्थः यथा यादृशः विधिः पूर्वः सन् अपि परं बाधते यथा तेन पूर्व विधेः अपि परं विधि बाधते यथा नुट् इति पूर्वं वर्तते ह्रस्वनद्यापनुट् वारिणाम् इत्यत्र वारि आम् इत्यवस्थायां नुट् ह्रस्वनद्यापनुट् इति सूत्रं पूर्वं वर्तते नुट् प्राप्तः इकोच विभक्तौ इत्यनेन सूत्रेण नुट् प्राप्तः किन्तु इकोच विभक्तौ परं वर्तते ह्रस्वनद्यापनुट् इति पूर्वं सूत्रं वर्तते अतः तत्र ह्रस्वनद्यापनुट् इत्यत्र स्वरितत्वपाठः क्रियते अतः ह्रस्वनद्यापनुट् इत्यनेन सूत्रेण अपि अनेनैव सूत्रेण तत्र नुट् भवति नुम् चिरिद्योद्भावेभ्यो नुट् इति वार्तिकस्य अनेन अतः तत्तत् सूत्रेषु स्वरितत्वपाठः क्रियते अतः अनेन अस्य वार्तिकस्य गतार्थता भवति इत्युक्तः विरमामि। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। सर्वान् प्रणम्य एत्येधत्यूर्षु इति सूत्रम् अधिकृत्य किञ्चित् वदामि। एत्येधत्यूर्षु इति सूत्रं समस्तसप्तम्यन्तं पदं वर्तते। अस्य विग्रहः वर्तते एतिश्च एततिश्च ऊश्च इति एत्येधत्यूठः तेषु एत्येधत्यूर्षु इत्यत्र इतरेतरयोः द्वन्द्वसमासः वर्तते। अतः एत्येधत्यूर्षु इत्यत्र एका जिज्ञासा भवति एत्येधत्यूर्षु इत्यत्र एजादि इति विशेषणं कुत्र अस्ति
एति इत्यत्र विशेषणम् अस्ति वा एधति इत्यत्र विशेषणम् अस्ति वा ऊठ इत्यत्र विशेषणम् अस्ति वा तर्हि एत्येधत्योः इत्यत्र एजाद्योः इति विशेषणं दीयते न तु ऊठः असम्भवात् तर्हि यतो हि कुत्रापि एजादि ऊठ न मिलति तर्हि सूत्रस्य अर्थः भवति अकारात् अव्यवहितोत्तर एजादि एति एजादि एधति ऊठ इत्येतदर्थं सम्बन्धी अचिपरे पूर्वपरयोस्थाने वृद्धिरेकादेशः स्यात् अस्य उदाहरणं वर्तते उपैति उपैधते पृष्ठौघा एजादि एति इत्यस्य उदाहरणं वर्तते उपैति एजादि एधति इत्यस्य उदाहरणं वर्तते उपैधते ऊठ इत्यस्य उदाहरणं वर्तते पृष्ठौघा उपैति अस्य सन्धिविच्छेदः वर्तते उपधन् एति इत्यत्र अकारः वर्तते उप इत्यत्र पकारोत्तर वर्तते अकारः अकारात् अव्यवहितोत्तर एजादि एति सम्बन्धी अच् परिवर्तते एक इत्यत्र एकारः तर्हि पूर्वम् आ वर्तते परम् ए वर्तते पूर्वपरस्थाने आ ए स्थाने वृद्धिः भवति ऐ तर्हि स्थितिः वर्तते उपधन् ऐ धन् ति वर्णसम्मेलनं कृते उपैति इति सिद्ध्यति उपैधते अस्य सन्धिविच्छेदः वर्तते उपधन् एधते इत्यत्र अकारः वर्तते उप इत्यत्र पकारोत्तर एकारः अकारात् अव्यवहितोत्तर एजादि एधति सम्बन्धी अच् परिवर्तते एधति इत्यत्र एकारः तर्हि पूर्वम् आ वर्तते परम् ए वर्तते पूर्वपरस्थाने आ ए स्थाने वृद्धिः भवति ऐ तर्हि स्थितिः वर्तते उपधन् ऐधन् धति वर्णसम्मेलनं कृते उपैधते इति सिद्ध्यति पृष्ठौघ अस्य सन्धिविच्छेदः वर्तते पृष्ठधन् गुहा इत्यत्र अकारः वर्तते पृष्ठ इत्यत्र सकारोत्तरति अकारः अकारात् अव्यवहितोत्तर ऊठ सम्बन्धी अच् परिवर्तते उहा इत्यत्र उकारः तर्हि पूर्वम् आ वर्तते परम् उ वर्तते पूर्वपरयोस्थाने आ उ स्थाने वृद्धिः भवति औ तर्हि स्थितिः वर्तते उपधन् औधन् पृष्ठधन् औधन् हः वर्णसम्मेलनं कृते पृष्ठौघः इति सिद्ध्यति अग्रे एत्येधत्योः इत्यत्र पुनः एका जिज्ञासा भवति एत्येधत्योः इत्यत्र एजादि इति विशेषणं न दीयते तर्हि को समस्या को दोषः वर्तते तर्हि उपेतः मा भवान् प्रेतितः इत्यत्र दोषः वर्तते इत्यत्र वृद्धिः भवति तर्हि एत्येधत्योः इत्यत्र एजादि इति विशेषणं न दीयते तर्हि सूत्रस्य अर्थः भवति अकारात् अव्यवहितोत्तर एधति ऊठ इत्येतदर्थं सम्बन्धी अच् परिपूर्वपरस्थाने वृद्धिरेकादेशः स्यात् तर्हि अकारः वर्तते उप इत्यत्र पकारोत्तरति अकारः अकारात् अव्यवहितोत्तर एति सम्बन्धी अच् परिवर्तते इतः इत्यत्र इकारः तर्हि पूर्वम् आ वर्तते परम् इ वर्तते पूर्वपरस्थाने आ इ स्थाने वृद्धिः भवति ऐ तर्हि स्थितिः वर्तते उपधन् ऐधन् तः वर्णसम्मेलनं कृते उपैतः इति अनिष्टप्रयोगस्य सिद्धिः भविष्यति तर्हि अस्य अस्मात् कारणात् एत्येतयोः इत्यत्र एजादि इति विशेषणं दीयते तर्हि सूत्रस्य अर्थः भवति अकारात् अव्यवहितोत्तर एजादि एति एजादि एधति ऊठ इत्येतदर्थं सम्बन्धी अच् परिपूर्वपरस्थाने वृद्धिरेकादेशः स्यात् तर्हि अकारः वर्तते उप इत्यत्र पकारोत्तरति अकारः अकारात् अव्यवहितोत्तर एजादि एति सम्बन्धी अच् परे इतः इत्यत्र इकारः नास्ति एति सम्बन्धी अच् परे अस्ति किन्तु एजादि एति सम्बन्धी अच् परे नास्ति तर्हि वृद्धिः न भवति तर्हि आदुरः इत्यनेन सूत्रेण आ ए स्थाने एक गुणः भवति तर्हि स्थितिः वर्तते उपधन् एधन्तः वर्णसम्मेलनं कृते उपेतः इति सिद्ध्यति इत्युक्त्वा विरमामः सुत्तिगन्तं पदम् इति सूत्रम् अधिकृत्य किञ्चित् वदामि सुत्तिगन्तं पदं द्विपदात्मकम् इदं सूत्रं सुत्तिगन्तं समस्तपदं पदं पदम् इति प्रथमार्थं भवति सुत्तिगन्तं पदम् इत्यत्र समासः वर्तते सुच्चात्मिं च इति सुत्तिगौतवन्तं यस्य शब्दस्वरूपं तत् सुत्तिगन्तम् अस्मिन् सूत्रे प्रत्ययकार्ये स्वार्थरूपस्थाने तदन्तस्य ग्रहणं परिभाषा तदा विधिः भवति कथं यतोहि अस्यां परिभाषायां वर्तते प्रत्ययवादबोधकं यत् प्रत्ययपदं तत् तदानीति उपदिश्यते प्रत्यय सुप्तिके इति प्रत्ययवादबोधकं यत् प्रत्ययपदं सुप्तिके इति प्रत्ययपदम् अतः तदानीति उपदिश्यते अतः अस्मिन् सूत्रे तदादित्या सुबंध तदादि तिगत तदादि संज्ञा स्यात् नमो राघवाय अतः पुनः एक जिज्ञासा भवति लघु लघु शंका भागवत संज्ञा पूर्वसूत्रेण नहीं प्राप्ता यतोहि
पूर्व सूत्र से अर्थात अर्थवत् धातु प्रत्यय प्रातिपदिकस्य अस्य सूत्रस्य अर्थः वर्तते धातु भिन्नं प्रत्यय भिन्नं प्रत्यांत भिन्नं अर्थवत् शब्द स्वरूपं प्रातिपदिक संज्ञं स्यात् तर्हि राजनगस पुरुषु इति समुदायः धातु नास्ति तथा धातु भिन्नं वर्तते प्रत्यय नास्ति तथा प्रत्यय भिन्नं प्रत्यय भिन्नः अस्ति एवञ्च प्रत्यांतस्ति यतोहि सुप्रत्ययः अन्ते वर्तते अतः राजनगस पुरुषु इति समुदायस्य प्रातिपदिक संज्ञा पूर्वसूत्रेण नैव सिद्धा तर्हि कथं दीक्षित महोदयैः वृत्तौ लिखितं वर्तते समासग्रहणं नियमार्थकं यत्र संघाते पूर्वभागः पदं तस्य चेत् भवत् तर्हि समासस्यैव अत्र अर्थवत् प्रत्ययः प्रातिपदिकम् अस्मिन् सूत्रे एकः परिभाषा प्रवर्तते एका परिभाषा प्रवर्तते प्रत्ययग्रहणे अस्मात् सविहितस्तदादेः तदन्तस्य ग्रहणम् अस्याः परिभाषायाः अर्थो वर्तते प्रत्ययमात्रबोधकं यत्र प्रत्ययपदं तत्र तदादिविधि उपदिश्यते तदादिविधि भवति तर्हि प्रत्ययमात्रबोधकं यत्र प्रत्ययपदम् अप्रत्ययघटक प्रत्ययपदम् अतः अस्मिन् सूत्रे तदादिविधि भवति अतः अर्थवत् धातुरप्रत्ययः प्रातिपदिकम् अस्य सूत्रस्य अर्थो भवति धातुभिन्नं प्रत्ययभिन्नं प्रत्यांतरादिभिन्नं अर्थवत् शब्दस्वरूपं प्रातिपदिक संज्ञं स्यात् तर्हि राजनगसपुरुषसूति समुदायः धातुः नास्ति तथा धातुः भिन्नः अस्ति प्रत्यय नास्ति अतः प्रत्यय भिन्नः प्रत्यांत तु अस्ति किन्तु प्रत्यांतरादिः नास्ति अतः प्रत्यांतरादि एव भिन्नः एवञ्च अर्थवत् शब्दस्वरूपमेव वर्तते अतः राजनगसपुरुषु इति समुदायस्य प्रातिपदिक संज्ञा पूर्वसूत्रेण सिद्धा अतएव दीक्षित महोदयैः वृत्तौ लिखितं वर्तते समासग्रहणं नियमार्थकं यत्र संघाते पूर्वभागः पदं तस्य चेत् भवति समासस्यैव अत्र पुनः जिज्ञासा भवति किं नाम प्रत्यांतदादित्वं तर्हि यदि प्रत्यांतरादित्वं नाम प्रकृत्यादित्वं प्रत्यांतरादित्वं स्वीक्रियते चेत् तर्हि अस्य अर्थः यस्मिन् समुदाये प्रकृति आदौ वर्तते एवञ्च प्रत्ययः अन्ते वर्तते स समुदायः प्रत्यांतरादिसमुदायः राजनगसपुरुषु इति समुदायः प्रत्यांतरादिसमुदायः वर्तते कथं तर्हि राजन् प्रकृति आदौ वर्तते एवञ्च सुप्रत्ययः अन्ते वर्तते अतः राजनगसपुरुषु इति समुदायः प्रत्यांतरादिसमुदायः न तु प्रत्यांतरादि भिन्नः अतः पूर्वसूत्रेण अर्थात् अर्थवत् धातुप्रत्ययः प्रातिपदिकम् इत्यनेन सूत्रेण अस्य प्रातिपदिक संज्ञा नैव सिद्धा तर्हि कथं दीक्षित महोदयैः वृत्तौ लिखितं वर्तते समासग्रहणं नियमार्थकं तर्हि प्रत्यांतरादित्वं नाम नहि प्रकृत्यादित्वं प्रत्यांतरादित्वं स्वीक्रियते अपि तु प्रत्ययविशिष्टत्वं प्रत्यांतरादित्वं स्वीक्रियते वैशिष्ट्यञ्च स्वानिष्ठचर्मावयवता निरूपकत्व स्वनिष्ठविधेयता निरूपित उद्देश्यता सनिष्ठ आद्यवता निरूपकत्व एतदुभयसम्बन्धेन तर्हि सुप्रत्ययः स्वानिष्ठचर्मावयवता सुप्रत्ययनिष्ठचर्मावयवता तन्निरूपकत्व राजनगसपुरुषु समुदाये वर्तते समुदाये एवञ्च पुनः सुप्रत्ययः स्वानिष्ठ विधेयता पुरुषनिष्ठ विधेयता नहीं सुनिष्ठ विधेयता तन्निरूपित उद्देश्यता पुरुषनिष्ठ उद्देश्यता तन्निरूपित नहीं तन्निष्ठ आद्यवता नास्ति अर्थात पुरुषनिष्ठ आद्यवता नास्ति अपि तु राजनिष्ठ आद्यवता वर्तते अतः द्वितीय संबंधः न गतः अतः एक सत्तेऽपि द्वयं नास्ति इति धिया राजनगसपुरुषु समुदायः प्रत्यांतरादिसमुदायः नास्ति अपि तु अतः प्रत्यांतरादि भिन्नं वर्तते अतः पूर्वसूत्रेण अस्य प्रातिपदिक संज्ञा सिद्धा अतएव दीक्षित महोदयैः वृत्तौ लिखितं वर्तते समासग्रहणं नियमार्थकं यत्र संघाते पूर्वो भागः पदं तस्य चेत् भवत् तर्हि समासस्यैव तेन वाक्यस्य न इति तभी आपके विचार से पदीयन्ते उत्तरोत्तरम् गुरुकुलस्य निर्माणं प्रचलति इदानीं तत्र टायल्स् इति तत्र सर्वत्र लगति रामरत्न भंगवते चित्रकूटपतिं कौसल्या संभूतं जानकी कंठपूरं सर्वेभ्यो नमो नमः अन्योन्याश्रय दोषस्य विषय विचारः क्रियते श्रीमता भगवता
पाणिनिना अष्टाध्यायी ग्रन्थे हलन्त्यम् इति सूत्रम् एकवारं पठितम् किन्तु भट्टोजिदीक्षितेन वैयाकरण सिद्धान्तकौमुद्यां हलन्तम् इति सूत्रं हलन्तं हलन्त्यम् इति द्विवारं पठितम् किं कारणम् इति मदीयः जिज्ञासा भवति भवद्भियुक्तं श्रीमता भगवता पाणिनिना अष्टाध्यायी ग्रन्थे हलन्त्यम् इति सूत्रम् एकवारं पठितम् किन्तु श्रीमता भट्टोजिदीक्षितेन वैयाकरण सिद्धांत कौमुद्यां हलन्त्यम् इति सूत्रं द्विवारं पठितं हलन्त्यं किं कारणम् इति भवद्भिः उक्तं तत्रुच्यते मया हलन्त्यम् आदिरन्तेन सहेता इत्यनयोः सूत्रयोः मध्ये अन्योन्याश्रय दोषः वर्तते तर्हि अन्योन्याश्रय दोषस्य वारणाय श्रीमता भट्टोजिदीक्षितेन वैयाकरण सिद्धांत कौमुद्यां हलन्त्यम् इति सूत्रस्य द्विवारं पठितम् क्या बोला भारद्वयं सूत्रम् श्रीमद्मता भगवता पाणिनिना अष्टाध्यायी ग्रन्थे हलन्त्यम् इति सूत्रम् एकवारं पठितम् किन्तु भट्टोजिदीक्षितेन सिद्धान्तकौमुद्यां हलन्त्यम् इति सूत्रं हलन्त्यम् इति द्विवारं पठितम् किमर्थं पठितं श्रीमद् हलन्त्यम् आदिरन्तेन सहेता इत्यनयोः सूत्रयोः मध्ये अन्योन्याश्रय दोषः वर्तते इति श्री भवद्भिः उक्तम् अतः कथं हलन्त्यम् आदिरन्तेन सहेता इत्यनयोः सूत्रयोः मध्ये अन्योन्याश्रय दोषः वर्तते इति मदीयः जिज्ञासा भवति भवद्भियुक्तं हलन्त्यम् आदिरन्तेन सहेता इत्यनयोः सूत्रयोः मध्ये कथम् अन्योन्याश्रय दोषः वर्तते इति भवद्भियुक्तः तत्रुच्यते मया हलन्त्यम् इत्यत्र एकः न्यायः प्रवर्तते वाक्यार्थज्ञाने पदार्थज्ञानं कारणम् अस्यार्थः वर्तते यावत्पर्यन्तं पदार्थज्ञानं न भवति तावत्पर्यन्तं वाक्यार्थज्ञानं न भवति तर्हि हलन्त्यम् इत्यत्र उद्देशपदार्थज्ञान यावत्पर्यन्तम् उद्देशपदार्थज्ञानं न भवति यावत्पर्यन्तम् अन्तपदार्थज्ञानं न भवति यावत्पर्यन्तं हल पदार्थज्ञानं न भवति तावत्पर्यन्तं हलन्त्यम् इति सूत्रं वाक्यार्थज्ञानं न भवति हलन्त्यम् इति सूत्रस्य तर्हि उद्देशपदार्थज्ञानं वर्तते उद्देश आद्योच्चारणम् अन्तपदार्थज्ञानं वर्तते यस्मात् पूर्वो अस्ति परो नास्ति सो अन्त्यः किन्तु हल पदार्थज्ञानं न भवति तर्हि हलन्त्यम् इति सूत्रं हल पदार्थ ज्ञानकरणाय आदिरन्तेन सहेता इति सूत्रस्य पार्श्वे गच्छति तर्हि आदिरन्तेन सहेता इत्यत्र इत्यस्य एकः न्यायः प्रवर्तते वाक्यार्थज्ञाने पदार्थज्ञानं कारणम् अत्रापि यावत्पर्यन्तम् आदिपदार्थज्ञानं न भवति यावत्पर्यन्तम् अन्तपदार्थज्ञानं न भवति यावत्पर्यन्तं सपदार्थज्ञानं न भवति यावत्पर्यन्तम् इत्पदार्थज्ञानं न भवति तावत्पर्यन्तम् आदिरन्तेन सहेता इत्यत्र वाक्यार्थज्ञानं न भविष्यति तर्हि आदिपदार्थज्ञानं वर्तते यस्मात् परो अस्ति पूर्वो नास्ति सो आदि अन्तपदार्थ यस्मात् पूर्वो परो नास्ति यावत्पर्यन्तम् अन्तपदार्थज्ञानं वर्तते यस्मात् पूर्वो अस्ति परो अस्ति पूर्वो अस्ति परो नास्ति सो अन्त्यः सः पदार्थज्ञानं वर्तते साहित्यं किन्तु इत्पदार्थज्ञानं न भविष्यति तर्हि आदिरन्तेन सहेता इति सूत्रम् इत्पदार्थज्ञानकरणाय हलन्त्यं सूत्रस्य पार्श्वे गच्छति हलन्त्यम् इति सूत्रस्य हल पदार्थज्ञानकरणाय आदिरन्तेन सहेता इति सूत्रस्य पार्श्वे गच्छति तर्हि इत्पदार्थज्ञानादीनां हल पदार्थज्ञानादीनाम् इत्पदार्थज्ञानं तर्हि एकः अन्योन्याश्रयस्य लक्षणं वर्तते स्वज्ञप्तिधीन ज्ञप्तिकत्वम् अन्योन्याश्रयत्वं स्व इत्पदार्थः तद ज्ञप्तिधीन ज्ञप्तिकत्वं हल पदार्थः स्व हल पदार्थः तद ज्ञप्तिधीन ज्ञप्तिकत्वम् इत्पदार्थम् तर्हि
हलन्त्याम् आदिरन्त्येन सहित इत्यनयोः सूत्रयोः मध्ये अन्योन्याश्रयदोषः वर्तते। हलन्त्यम् इत्यत्र एकः न्यायः प्रवर्तते वाक्यार्थज्ञाने पदार्थज्ञानं कारणम्। अस्य न्यायस्य अर्थः वर्तते यावत्पर्यन्तं पदार्थज्ञानं न भवति तावत्पर्यन्तं वाक्यार्थज्ञानं न भवति। यावत्पर्यन्तं हलपदार्थज्ञानं न भवति यावत्पर्यन्तं अन्तपदार्थज्ञानं न भवति यावत्पर्यन्तं उद्देशपदार्थज्ञानं न भवति तावत्पर्यन्तं हलन्त्यम् इति सूत्रस्य वाक्यार्थबोधनं भविष्यति। अन्तपदार्थस्य अर्थः वर्तते यस्मात् पूर्वो अस्ति परो नास्ति सः अन्त्यः। उपदेशपदार्थस्य अर्थः वर्तते उपदेश आद्योच्चारणः। किन्तु हलपदार्थस्य अर्थः नास्ति। एवञ्च हलपदार्थस्य अर्थः नास्ति। अतएव हलन्त्यम् इति सूत्रम् आदिरन्त्येन सहित अस्य सूत्रस्य पार्श्वे अस्ति। आदिरन्त्येन सहित इत्यत्रापि वाक्यार्थज्ञानं पदार्थज्ञानं कारणम् इति परिभाषा न्यायः प्रवर्तते। यावत्पर्यन्तम् आदिपदार्थज्ञानं न भवति यावत्पर्यन्तम् अन्तपदार्थज्ञानं न भवति यावत्पर्यन्तं सहपदार्थज्ञानं न भवति यावत्पर्यन्तम् इत्पदार्थज्ञानं न भवति तावत्पर्यन्तम् आदिरन्त्येन सहित अस्य सूत्रस्य वाक्यार्थबोधनं भवति। आदि पदार्थस्य अर्थः वर्तते यस्मात् पूर्वो नास्ति परो अस्ति सः आदि। अन्त्य इति पदार्थस्य अर्थः वर्तते यस्मात् पूर्वो अस्ति परो नास्ति सः अन्त्यः। सः पदार्थस्य अर्थः वर्तते साहित्यः। किन्तु इत पदार्थस्य अर्थः नास्ति। अतः आदिरन्त्येन सहित हलन्त्यं सूत्रस्य पार्श्वे सेवति। ये कहाँ का होती हलपदार्थज्ञानं वर्तते एवञ्च हलपदार्थज्ञानादि इत्पदार्थज्ञानं वर्तते। अन्योन्याश्रयदोषस्य लक्षणं वर्तते स्वज्ञप्तिघ्निर्ज्ञप्तिकत्वम् अन्याश्रयत्वम्। स्वज्ञप्तिघ्निर्ज्ञप्तिकत्वम् अन्याश्रयत्वम्। स्व इति पदार्थः तद् ज्ञप्त्यधीनज्ञप्तिकत्वं हलपदार्थे वर्तते। एवञ्च स्व हलपदार्थः वर्तते तद् ज्ञप्त्यधीनज्ञप्तिकत्वम् इति पदार्थे वर्तते। अतः हलन्त्यम् आदिरन्त्येन सहित इत्यनयोः सूत्रयोः मध्ये अन्योन्याश्रयदोषः वर्तते इति भवद्भिः उक्तम्। ज्ञान हो गया। अनेकालसित सर्वस्य इति सूत्रमादाय यद्यपि अनुजेन उक्तं तथापि तत्र तत्त्वबोधिन्यां यत्किमपि लिखितं तत् स्वमति यथामति वक्तुमिच्छामि। अनेकालसित सर्वस्य इति सूत्रमस्ति। अनेकालसित इति समस्तं प्रथमान्तं पदं सर्वस्य इति षष्ठन्तं पदम्। अनेकालसित इत्यत्र समासः अस्ति। न एकः अनेकः अनेकः अल यस्य सः अनेकाल स इत्यस्य सः अनेकः अल यत्र अथवा यस्य असौ अनेकाल अनेकाल च सिच्च इति अनेक समाहारः अनेकाल सित् प्रथमान्तम् अस्ति। अस्य अर्थः स्पष्टमेव अस्ति यत् अनेकाल आदेशः सिच्च यः आदेशः सः सर्वस्य स्थानिनः स्थाने भवति। उदाहरणमस्ति किम् समस्ति स्वीकारे अनेकाल अनेकालिति इति प्रथमान्तम् तत्र अनेकालसित् अस्ति विभक्ति न श्रूयते। अनेकाल यदि तत्र समासं न स्यात् तर्हि अनेकाल इति एकं पदं स्यात् इति भिन्नं पदं स्यात्। समासे
समासे लागू। हाँ, ये तुम्हारे समासे लागू समास युग है। सर्वस्य इत्यस्य कथम अन्वयः क्रियते भवेत् यदा समासः समासे सति अन्वय कर्तव्य तो नियमः है। समासा भवेति किंतु समासे लागू पदद्वय करना यदि समासस्य योग्यता अस्ति तर्हि पदद्वय उच्चारणापेक्षा समस्तमपि एकं पदम् उच्चार्यते महल्लागु अतएव अत्र समासः अन्वयस्तु भवति समासः जैसे देवदत्तः रामदत्तः इति एवं क्रियते चकाराभावेति चकारं विना चकारार्थो उच्चारणम् आवश्यकम् अन्वयः भवति। अतः अनेकाल स्थिति समस्तमस्ति यथा सूत्रमस्ति अस्तेर्भू तस्य अर्थः अस् धातोः स्थाने भू आदेशः स्यात् तदा इदानीं भू आदेशः यः अस्ति सः अनेकाल अस्ति अतः समग्रस्य अस् धातोः स्थाने भवति तदा बभूव इत्यादीनां प्रयोगानां सिद्धिः भवति। एवं च शितः उदाहरणमस्ति इदम इष् इदं शब्दस्य स्थाने समग्रस्य इदं शब्दस्य स्थाने इष् आदेशः भवति इतः इति सिद्ध्यति। इदानीमत्र कश्चन पृच्छति यत् अनेकालग्रहणं किमर्थं सूत्रे सूत्रमस्तु सित् सर्वस्य अनेकालग्रहणाभावेपि अस्तेर्भूः इत्यादिषु क्षतिर्नास्ति यथा तस्य अर्थः अस्ति अस् धातोः स्थाने भू आदेशः स्यात् तर्हि अस्माभिः यत्र निर्दिश्यमानस्य आदेशाः भवन्ति इति परिभाषायाः सञ्चारं कृत्वा तत्र समग्रस्य अपि अस् धातोः स्थाने भू आदेशः करिष्यते बभूव इत्यादीनां प्रयोगानां सिद्धिः भविष्यति क्षतिर्नास्ति। तर्हि उच्यते एवं भवितुमर्हति एक सूत्रमस्ति अलोन्त्यस्य तर्हि तस्य सूत्रस्य प्रवृत्तिर्भविष्यति तदा अस् धातु घटकीभूतस्य सकारस्य स्थाने भू आदेशः भविष्यति अतः अनेकालग्रहणस्य आवश्यकता अस्ति। निर्दिष्टमान परिभाषा प्रवृत्ति स्थले अलोक्य परिभाषा न भवति अतएव निर्दिष्टमानस्य निमित्तं निमित्ति अन्यस्य कार्यं स्यात् अपि तु निर्दिष्टमानस्य स्थाने एव कार्यं स्यात् तर्हि अनेकाले पदाभावे निर्दिष्टमान परिभाषया समग्रस्य अस्ति इत्यस्य भू आदेशः सिद्धः अनेकालग्रहणं किमर्थं तर्हि अन्यत्र उदाहरणं देयं तत्रैव कश्चन मध्ये आक्षेपति यदि न च अलोन्त्यस्य इति शङ्क्यम् अलोन्त्यस्य इति न शङ्क्यं तत्र उत्तरयति यत् गिच् इत्यनेन नियमः करिष्यते एकः कः नियमः गित् आदेशः अन्त्यस्य स्थाने स्यात् किमर्थम् अलोन्त्यस्य अस्य तात्पर्यमस्ति आदेशः अन्त्यस्य अलः स्थाने स्यात् एवं च गिच् इति अपि सूत्रमस्ति अस्यापि सः एव अर्थः गित् आदेशः अन्त्यस्य स्थाने स्यात् तर्हि सिद्धे सति आरभ्यमाणो विधिर्नियमः कल्पते तर्हि गिच् इत्यनेन नियमः क्रियते गित् आदेशः अन्त्यस्य स्थाने स्यात् अन्त्यस्य गित् आदेशः एव अन्त्यस्य स्थाने स्यात् एतादृशः नियमः क्रियते। इदानीं यः भू आदेशः सः नास्ति गित् अतः सः अन्त्यस्य स्थाने न भविष्यति इति तत्र समाहितमस्ति समाधानम्। पुनः अत्र अनेकाल सर्वस्य तदनन्तरम् अत्र उच्यते यत् अनेकाल सित् सर्वस्य इत्यस्य तत्र वृत्तौ मूले लिखितं ग्रन्थकारेण अष्टाभ्य औष इत्यादौ आदेः परस्य इत्येतदपि परत्वात् अनेन बाध्यते परत्वात् इति अंशं स्वीकृत्य तत्र तत्त्वबोधिनीकारः लिखति यत् अत एव आदेः परस्य इति पृथक् उक्तं पृथक् सूत्रितं तस्य आशयः अयमस्ति यत् तत्र महान् विचारः अस्ति केनचित् उक्तं यत् आदेः परस्य इति पृथक् सूत्रं किमर्थं तस्मादित्युत्तरस्य इत्यस्मिन्नेव सूत्रे आदेः इत्येव सूत्रतां तत्र लाघवम् अस्ति परस्य इति कथनस्य आवश्यकता नास्ति एकमेव सूत्रं भविष्यति तस्मादित्युत्तरस्य आदेः इत्येव सूत्रतां तर्हि तर्हि उच्यते यदि तस्मादित्युत्तरस्य इत्यस्मिन् सूत्रे आदेः परस्य अस्य समावेशः क्रियते तदा तस्मादित्युत्तरस्य इति सूत्रम् अनेकाल्सित् सर्वस्य सूत्रापेक्षया परं सूत्रमस्ति तर्हि यदि परमस्ति चेत् आदेः परस्यापि परमेव भविष्यति तर्हि यद् मूले उक्तं परत्वादनेन बाध्यते तत् न सम्भवति। ओम आदेः परस्य इत्यस्य आदेः परस्य इति एव परं शास्त्रं भविष्यति
अनेकांशित सर्वस्य इत्यस्य परत्वहानि भविष्यति। अतः तत्र न तस्मादित्युत्तरस्यादेः इति न सूत्रं कृतं। पुनः अत्र तस्मादित्युत्तरस्यादेः इति न सूत्रितं। पुनः अत्र प्रश्नः भवति यत् अस्य तस्मात् इत्यस्य पाठः तस्मात् इत्यस्य सूत्रम् आदे इत्यस्य स्थाने योज्यम् आदे इत्यस्य अत्र न योज्यम् किन्तु इदं तत्र योज्यम् तदा तस्मात् इत्यस्य आदे एतदपि अस्ति तत्र आदेः इत्यत्रैव तस्मादित् इति पठ्यताम् तत्सर्वम् अस्ति तर्हि तत्र तदा आदे इत्यस्य परत्वं सुतरां आदेः परस्य यदि अत्र अस्य पाठः क्रियते तदा तु आदेः परस्य इति यदि पाठः क्रियते तदा अनेकाल्सित् सर्वस्य इति सूत्रं यथा आदेः परस्य अस्य बाधकमस्ति तथा तस्मादित्युत्तरस्य इत्यस्यापि बाधकः भविष्यति। यदि बाधकः भविष्यति चेत् हानिः अस्ति। अष्टाभ्याम् इत्यत्र उत्तरस्य इति अंशस्य प्रवृत्तिर्न भविष्यति। तदा ब्राह्मण अष्टौ ब्राह्मणजस् अष्टञ्जस् इति अस्ति इति अवस्थायाम् इदानीम् उत्तरस्य इति अंशः न प्रवर्तते अष्टाभ्याम् इत्यत्र। तदा अस्य अर्थः भविष्यति अष्टन् शब्दात् नाम परयोः पूर्वयोः अपि कुत्रापि जस् ससौ स्यातां तत्र औषादेशः भविष्यति। इदानीम् उत्तरस्य मने अष्टम शब्दात् ब्राह्मणाः अष्टम शब्दात् उत्तरमेव तत्र विभक्ति प्रत्ययः न वाक्य संस्कार पक्षे ब्राह्मण जस् अष्टं जस् इति अस्ति। इदानीम् अष्टं शब्दात् पूर्वमपि जस् अस्ति परमपि जस् परेपि जस् अस्ति परेपि जस् विभक्ति। अतः इदानीं कश्चन नियामकः नास्ति यत् उत्तरस्य जस् उत्तरयोः जस्सोः औ स्यात्। तदा सामान्यतया तत्र अष्टशब्दावधिकयोः जस्सोः औ स्यात् इति अर्थः भविष्यति। उभयरूपेण। अतः तत्र अतः अत्र हानिः अस्ति। अतः अत्र ब्राह्मणोत्तर यः जस् विभक्तिः तस्यापि स्थाने औसादेशापत्तिः अस्ति। अतः एवं सूत्रं न करणीयम् इति अस्ति। एवं च तत्र इतोपि अस्ति विचारः। अत्र केचित् निष्कर्षम् आहुः इति कृत्वा तत्र अन्येषाम् आचार्याणां मतम् अस्ति यत् अनेकाल्सित् सर्वस्य इति सूत्रात् पराक् अस्माभिः यद्यपि लाघवाय तस्मादित्युत्तरस्यादेः इति यदि सूत्र्यते तदा तर्हि तु सर्वादौ इदानीं क्रमः जातः तस्मादित्युत्तरस्यादेः अनेकाल्सित् सर्वस्य। तर्हि तस्मिन्निति निर्दिष्टे पूर्वस्य इत्यस्मात् निर्दिष्टग्रहणस्य अनुवृत्तिः भविष्यति। तर्हि उच्यते तदपि सूत्रं पूर्वमेव सूत्र्यताम्। अयं क्रमः तस्मिन्निति निर्दिष्टे पूर्वस्य तस्मादित्युत्तरस्यादेः अनेकाल्सित् सर्वस्य। इदानीम् आदेः इति अंशं प्रति अनेकाल्सित् सर्वस्य अस्य परत्वमपि सिद्धम् एवं च तस् निर्दिष्टपदस्य अनुवृत्तिः अपि भविष्यति। परन्तु एतादृशे कृते तत्र यथा अनेकाल्सित् सर्वस्य इति सूत्रं यथा आदेः परस्य इत्यस्य बाधकः अस्ति तद्वत् अविशेषात् तस्मादित्युत्तरस्य अस्यापि बाधकः भविष्यति चेत् सः एव दोषः। तस्मादिति अंशमपि परत्वात् तर्हि तदेव दोषः यः पूर्वः आसीत्। तत्र उक्तमस्ति यत् अष्टाभ्याम् इत्यत्र दिग्योगपञ्चमी अस्ति यतः व्याप्तिन्यायेन इति किमपि लिखितमस्ति तत् दिग्योगलक्षणापञ्चमी। दिग्योगलक्षणापञ्चमी अस्ति। अतः अष्टन् शब्दात् परयोः पूर्वयोः उभयोः अपि व्याप्तिन्यायेन इति तत्र लिखितमस्ति। व्याप्तिन्यायेन
व्याप्तिन्यायः अस्ति कथमस्ति इति कथं ज्ञायते तर्हि तत्र उक्तमस्ति यद् व्याप्तिन्यायस्तु सूत्रकार्येणैव ज्ञापितः प्राग्रीश्वरान्निपाताः इत्यत्र। यद्यपि सूत्रं प्रागीश्वरान्निपाताः इति कर्तुं शक्यते तदा अर्थः भविष्यति ईश्वर पद घटिते घटितं यत् शास्त्रं तत् अधिरीश्वरे अत्र पर्यन्तमेव गमिष्यति। प्रथमोपस्थितत्वात् तन्निवृत्त्यर्थं रेफ विशिष्ट ग्रहणं कृतं। तर्हि ग्रन्थकारः ज्ञापयति यत् व्याप्तिन्यायः नाम यत्र यत्र ईश्वरपद घटितत्वं तत्र ततः प्रागस्य अधिकारः इति एतादृशम् अर्थं ज्ञापयति प्रायः। तदा यदि विशिष्टम् ईश्वरपदं यत्र कुत्रापि विदिश्यते तावत्पर्यन्तं तस्य अधिकारः ज्ञातुं शक्यते न। अत्र एवमस्ति यद् व्याप्तिन्यायः भवति न वा भवति अस्य विषये प्रमाणं वदति यद् व्याप्तिन्यायस्तु सूत्रकार्येणैव ज्ञापितः इति कृत्वा तत्र लिखितमस्ति प्रागीश्वरान्निपाताः इत्यत्र सूत्रे। यद्यपि सूत्रं प्रागीश्वरान्निपाताः इति कर्तुं शक्यते तत्र रेफस्य आवश्यकता नास्ति तदा अर्थः भविष्यति ईश्वरपद घटितं यत् शास्त्रं तस्य इदं तात्पर्यं यदि तत्र रेफ विशिष्टस्य ग्रहणं न स्यात् तर्हि ईश्वरपदं यावदपि गन्तुं शक्नोति और तत्रापि गन्तुं भवति न भवति। रेफ विशिष्टस्य पदस्य भागे प्राग्-ईश्वरात् इति सूत्रं स्यात्। प्राग्-ईश्वरात् तर्हि ईश्वरपदं अधिरीश्वरे यत् सूत्रम् अधिरीश्वरे यत् सूत्रं तत्रापि ईश्वरः ईश्वरे तत्रापि ईश्वरः तर्हि भवदपि न भवति। किन्तु यदि रेफ विशिष्टस्य ग्रहणं स्यात् तदा भवति। मन्ये व्याप्ति न्याय सिद्धांत यदि रेफ रहितः पाठः स्यात् प्रागीश्वरान्निपातः रेफ रहितः पाठः स्यात् तदा अधिरीश्वरे इत्यत्रापि ईश्वरः दर्श्यते ईश्वरे तोषणो इत्यत्रापि दर्श्यते। तो इष्टस्थले स्यादपि न स्यात् अयमेव व्याप्ति न्यायः। अधिरीश्वरे इति प्रथमोपस्थितः वर्तते। तर्हि स्यात् तत्र गुरोः एवं लिखितमस्ति ओम प्रथमोपस्थित न तदापि ईश्वर घटिता प्रथमोपस्थितः अधिरीश्वरे इति सूत्रं वर्तते। अतः तावत्पर्यन्तमेव अधिकारः गच्छति अग्रे न गच्छति तर्हि किमर्थं रेफ विशिष्टः तत्र तर्हि ज्ञायते व्याप्तिन्यायः ईश्वरपदेन यथा अधिरीश्वरे इत्यस्य ग्रहणं तत्रापि गच्छति तत्रापि न यदि विशिष्टस्य ग्रहणं न स्यात् तर्हि ईश्वरपर्यन्ते अधिरीश्वरे एतावदपि गच्छेत् तत्रापि गच्छेत्। यद्यपि पूर्वोपस्थितत्वात् अत्रैव गच्छेत् अधिरीश्वरे तत्र न गच्छेत् यदि कदाचित् किन्तु तदा कथञ्चित् उच्येत यत्र यत्र ईश्वरपद घटितत्वं तत्र तत्र एतस्य सूत्रस्य अधिकारः। तर्हि ईश्वर यदि व्याप्तिरेवं स्यात् यत्र यत्र ईश्वरपद घटितत्वं तत्र तत्र सूत्रस्य विनियोगः। तर्हि अधिरीश्वरे ईश्वरपद घटितत्वं तत्रापि इति व्याप्ति तस्याः व्याप्तिः निवारणाय यत्र यत्र रेफ विशिष्ट ईश्वरस्य घटितत्वं तत्र व्याप्ति मतलब अर्थात व्याप्ति न्याय मानं किमस्ति इति तत्र ज्ञापयति। यथा यथा प्रागीश्वरान्निपाताः इत्यत्र यद्यपि प्रागीश्वरान्निपाताः इत्यपि वक्तुं शक्यते तदा प्रथमोपस्थितत्वात् अधिरीश्वरे इत्यन्तम् एव गमिष्यति अस्य सूत्र इदं सूत्रं। तदा ईश्वरे तोषण कसनो अत्र प्राप्तिः नास्ति तथापि तद् व्यावृत्तये रेफ विशिष्ट ग्रहणं कृतं सूत्रकारेण अर्थात् सः अर्थात् एतेन किं ज्ञायते यद् व्याप्तिग्रहः भवति यत्र यत्र ईश्वरपद घटितत्वं तत्र ततः प्रागस्य अधिकारः। उपस्थिते सत्ये यदि व्याप्ति एवं दर्श्यते तदा तत्रापि गमिष्यति। तस्मात् रेफ विशिष्टस्य ग्रहणम् आवश्यकं व्याप्ति न्यायस्य प्रवृत्तिः न स्यात्। परन्तु गुरुः तत्र लिखितं तद्वद् अत्रापि अष्टाभ्यास इत्यत्र तद्वदेव पंच दिग्योग लक्षणा पंचमी अस्ति तर्हि अत्र व्याप्तिग्रहः कथं भूतः भविष्यति
मने यथा अवदित्वं परं प्रति वर्तते तद्वदेव पूर्वं प्रति अपि अस्ति। यथा यथा दिगर्थका सत्तापन यथा पर शब्द योगाद पंचमी तदा पूर्व शब्द योगाद अभिप्राय क्योंकि यत्र यत्र परत्वम तत्र तत्र पूर्वत्वम अत्रापि व्याप्ति न्याय तस्मात् पूर्वस्मिन् याजस्मि भक्ति तत्रापि औस्प्राप्त परे या तत्रापि प्राप्त तत्रापि अत्रापि व्याप्ति न्याय अतः व्याप्ति न्याय न यथा पूर्वस्य परस्य इत्यस्य अध्याहार इत्येते जो लक्षणं मन्त्रे स्वीकृतं तत्र पूर्व इत्यस्य अध्याहार प्राप्त यथा परस्मिन् योगे तथा पूर्वस्मिन् योगे व्याप्ति न्याय अतः व्याप्ति न्यायेन तत्र अष्टम शब्दात् पूर्वयोः अपि जससोः औस् आपत्तिः अस्ति अतः अयं क्रमः न स्वीकर्तव्यः इति तत्र उक्तमस्ति। एवं च तत्र लिखितमस्ति अन्ये तु अन्येषामाचार्याणां मते तत्र उक्तं यथा श्रुत सूत्र निराकरणायैव मनोरमां योजयन्ति यथा श्रुत सूत्र निराकरण परतयैव मनोरमां योजयन्ति अन्ये तु आदेः परस्य अनेकाल्सित् सर्वस्य पृथक् सूत्रितं तस्यैव योजनाय मनोरमायां तत्र तत् निराकरण परतयैव मनोरमां योजयन्ति इति अस्ति। अन्ये तु अर्थात् ते कथयन्ति यत् अयमपि पक्षः साधु कथं नाम तस्मिन्निति निर्दिष्टे पूर्वस्य तस्मादित्युत्तरस्यादेः एवं च अनेकाल्सित् सर्वस्य अयमपि पक्षः साधुः अस्ति मनोरमां योजयन्ति। कथं ते कथयन्ति यत् मनोरमायां यत् उक्तं तस्मादित्युत्तरस्यादेः इति तु न सूत्रितं तर्हि अनेकाल्सित् सर्वस्य इति सूत्रात् प्राङ् न सूत्रितम् इति नार्थः अपि तु इति नार्थः। किमर्थं यदि अयम् अर्थः स्वीक्रियते तर्हि अग्रे मनोरमायाम् उक्तमस्ति आदेः इति अंशे आदेः इति अंशस्य सर्वादेशबाधकत्वापत्तेः तर्हि स्वग्रन्थविरोधः अतः तद् ग्रन्थानुकूल्यायैव अस्माभिः स्वमरूपं शब्दस्य शब्दसंज्ञा इति सूत्र अस्मात् प्राज्ञ सूत्रितम् इति तात्पर्यं तत्र अवगन्तव्यम् इति अन्ये वदन्ति। तथा सति एवं च दोषपरिहारमपि ते कुर्वन्ति। एवं च तस्मिन् इति विषये इदानीं तत्र समये अत्रैव विरमामः। जब संध्या काल बीत जाए तब अध्यापन इसलिए छह बजे आते संध्या काल योऽन्तः प्रविश्य मम वाचमिमां प्रसक्तां सञ्जीवयत्यखिलशक्तिधरः स्वधाम्ना अन्यां सहस्रचरणश्रवणत्वगाधि प्राणान् नमो भगवते पुरुषाय तुभ्यम्। अत्र समुपस्थितान् गुरुचरणान् ध्यायम् उपस्थितान् च विद्यार्थिनः यथायोग्यं प्रणिपत्य अहं सिद्धान्तकौमुद्यां सिद्धान्तकौमुद्यां उपस्थितम् अणुदित सवर्णस्य चाप्रत्ययः इत्यस्मिन् सूत्रे किञ्चित् वक्तुमुत्साहे। सूत्रेऽस्मिन् पञ्चपदानि सन्ति। अणुदित सवर्णस्य चाप्रत्ययः इति सूत्रम् अण् उदित सवर्णस्य च अप्रत्ययः इत्यादि पदानि सन्ति। अण् इति प्रथमान्तम् उदित इति प्रथमान्तम् सवर्णस्य इति षष्ठ्यन्तं च इति अव्ययम् अप्रत्ययः इत्यपि प्रथमान्तं पदम्। अस्य अर्थः वर्तते विधिय अप्रत्ययः अण् उदित च सवर्णस्य संज्ञा स्यात्। इदं सूत्रं संज्ञासूत्रं वर्तते। अत्र उच्यते अत्र पञ्चपदानि इत्युक्तं तर्हि चत्वारि एव पदानि इति स्वीक्रियतां यतोहि अणुदित इत्यत्र समस्तं पदम् इति स्वीक्रियतां किमर्थं न स्वीक्रियते तदा उच्यते अप्रत्यय इत्यस्य सविशेषण तत् एकः न्यायः वर्तते सविशेषणान्वृत्तेन वृत्तस्य विशेषणयोगो न अतः तस्मात् तत्र समासः कर्तुं न शक्यते अतः समस्तं पदं वर्तते। अत्र उच्यते अप्रत्ययगतं यत् प्रत्ययपदं तत् पारिभाषिकं वर्तते। तत् विधीयमानं नाम विधीयते असुर प्रतीयते असुर प्रत्ययः प्रतीयते नाम विधीयते यः विधानस्य विषयः
पारिभाषिक प्रतीयते प्रत्ययः इत्यस्मिन् अर्थे प्रत्ययः पारिभाषिकः व्युत्पत्ति अध्यायः भवति यौगिकः शब्दः तर्हि पारिभाषिकः पारिभाषिक शब्दः कः भवति कश्चन अर्थविशेषे कश्चन संकेते तदा सशब्दः पारिभाषिकः यथा प्रतीति आदेशर्थे भगवान् प्राणी संकेतयति लौकिकमर्थं परित्यज्य तस्मात् पारिभाषिकः तर्हि प्रत्ययः इत्यस्य अर्थः ज्ञानम् एवं च प्रतीयते इति प्रत्ययः विधीयमानः उपसर्गबलात् तस्य अन्य अर्थः प्रत्यय संज्ञा के लिए हाँ यदि संज्ञा गृह्यते तदा पारिभाषिकः ओम ओम तदा पारिभाषिकः तर्हि अत्र विधीय प्रतीयते असौ प्रत्ययः विधीयते प्रतीयते नाम विधीयते अत्र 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 उच्यते अप्रत्ययघटकं घटकः प्रत्ययः प्रत्ययपदं विधीयमानपदं तथा च अर्थः भवति विधीयमान भिन्नः विधीयमान भिन्नः तर्हि विधीयमान नयर्थः भेदः तर्हि तत्र नयर्थः भेदः प्रत्ययः विधीयमानपरम् अतः विधीयमान भिन्नः आड् उदि च सवर्णानां ग्रहणं सवर्णानां ग्राहको भवतु इत्यर्थः आगच्छति अत्र उच्यते अत्र अप्रत्ययघटकं प्रत्ययपदं तत्र द्विविधं वर्तते यत् प्रत्ययसंज्ञकपरं प्रत्ययघटकप्रत्ययपदं द्विविधं वर्तते अप्रत्ययघटकप्रत्ययपदं द्विविधं वर्तते एकं प्रत्ययसंज्ञकपरं एकं पारिभाषिकम् एकं च तत्र व्युत्पत्तिलब्धः यः अर्थः आगच्छति सः एव यौगिकम् संज्ञापरं यौगिकः तत्र प्रतीयते विधीयते इति यौगिकः अतः अत्र मतद्वयं वर्तते तत्र प्राचीनानां मतं नाम अयमेव मतं दीक्षितः इदमेव मतं दीक्षितः आशिस्त्रियत् अमुमतम् अशिस्त्रियत् प्रतीयते विधीयते इत्याकारः ओम अतः सः अयम् अर्थः नाम अप्रत्ययघट प्रत्यय विधीयमानपरम् इति दीक्षितः स्वीकरोति अत्र उच्यते विधीयमानपरं किमर्थं स्वीकृतं प्रत्ययसंज्ञकपरमेव स्यात् तर्हि तदा उच्यते यतः अस्माकं सवर्णवारणं यथा प्रत्ययस्य सवर्णवारणम् आवश्यकं तद्वदेव आगमादेशयोः अपि सवर्णवारणम् आवश्यकं तदर्थं तत्र विधीयमानपरं स्वीक्रियते यौगिकत्वं स्वीकारः क्रियते तर्हि तदा उच्यते संज्ञकः परः स्यात् दोषः स्यात् ओम अतः तदा च यौगिकत्वं स्वीक्रियते तदा उच्यते तदा अस्य अर्थः भवति विद्यमान भिन्नः आड् उदिच्च सवर्णस्य संज्ञा स्यात् यदि अत्र उच्यते अत्र नव्यैः उच्यते अप्रत्ययघटप्रत्ययपदं प्रत्ययसंज्ञकं यतो किं प्रत्ययसंज्ञापरं यदि तदा च अर्थः भवति प्रत्ययसंज्ञकभिन्नः आड् उदिच्च सवर्णस्य संज्ञा स्यात् तर्हि अत्र उच्यते यदि विधीयमानपरं स्वीक्रियते तर्हि विधीयमानार्थपरकत्वेन तत्र आदेशागमयोः अपि ग्रहणं सम्भवति नाम सवर्णधारणं सम्भवति चेत् पुनः तत्र एकं वार्तिकम् अस्ति अप्रत्यादेशकिन्मित इति वक्तव्यं तर्हि अत्र उक्तम् अप्रत्ययः आदेशः भिन्नः तित् कित् मित् भिन्नः सवर्णानां ग्रहणं अनेन सवर्णानां ग्रहणं न भवति इत्यर्थः आगच्छति वार्तिकं वर्तते वार्तिकस्य अप्रत्यादेशतित् किन्मित इति वक्तव्यम् अप्रत्यय आदेशतित् किन्मित इति वक्तव्यम् ओम अतः अस्य वार्तिकस्य वैयार्थ्यं स्यात्
निषेधस्य उपसंख्यां निषेधात् अतः अस्य बाधिकस्य यदि विधीयमानत्व यदि यौगिकत्व स्वीक्रियते तर्हि अस्य वैयार्थम् अस्य बाधिकस्य वैयार्थं स्यात् अतः तदर्थं प्रत्ययसंज्ञा रूढ्या ओम् अतः रूढ्या शक्त्या प्रत्ययसंज्ञकपरम् एव अत्र स्वीकार्यः न विधीयमानपरम् तर्हि तथा उच्यते अतः तर्हि अतः प्रत्ययसंज्ञापरं रूढ्या शक्त्या प्रत्ययसंज्ञापरम् एव अत्र अप्रत्ययघट प्रत्ययपदं स्वीक्रियते श्री गुरुभ्यो नमः। इको गुण वृद्धि इति सूत्रमाश्रित्य किञ्चित् वच्मि। तर्हि इको गुण वृद्धि सूत्रेऽस्मिन् द्वे पदे स्तः। एकः इति षष्ठ्यन्तानुकरणं प्रथमान्तं पदं, गुणवृद्धि इति समस्तं प्रथमान्तं पदं। गुणवृद्धि इत्यत्र गुणश्च वृद्धिश्च इति गुणवृद्धि इति तृतीयोगदन्तः समासः वर्तते। तर्हि अत्र प्रश्नः भवति यत् संज्ञकस्य वृद्धि शब्दस्य कथं पूर्वप्रयोगो नास्ति। तर्हि अयमेव अनेनैव निर्देशेन ज्ञाप्यते पूर्वनिपातप्रकरणम् अनित्यं वर्तते अतः अनित्यत्वात् अत्र न प्रवर्तते, नाम वृद्धि शब्दस्य पूर्वप्रयोगो न भवति इति। एवञ्च एकः इत्यत्र षष्ठ्यन्तान् आपत्तिरपि अत्र अप्रमाणमपि आपाद्यमानं कथं प्रमाणम् अत्र तु आपत्तिः अन्यत् प्रमाणस्य उभयोरपि पाठः वर्तते। गुणवृद्धि शब्दस्यापि पाठः वर्तते, वृद्धि गुण इत्यस्यापि पाठः वर्तते। तर्हि राजदन्तादिषु कस्य पाठः? उभयोः गुणवृद्धि इत्यस्यापि पाठः। राजदन्तादिषु अनियमः अच्छा तो राजदन्तादिषु पूर्वं यदि कदाचित् तस्य कदाचित् तस्य अनियमः एव कदाचित् गुणस्य पूर्वं प्रयोगः कर्तव्यः आवश्यकः अथवा प्रमाणान्तरमपि अस्ति पूर्वनिपातप्रकरणम् प्रमाणान्तरं तेनैव प्रमाणेन तर्हि पूर्वनिपातप्रकरणं नित्यं वर्तते, अनित्यत्वात् वृद्धिशब्दस्य पूर्वप्रयोगो नास्ति। एवञ्च एकः इत्यत्र षष्ठ्यन्तानुकरणं प्रथमान्तं पदं वर्तते। तर्हि इयं परिभाषा पदोपस्थापिका परिभाषा वर्तते। अतः अत्र यत्र तत्र एवञ्च विधीयते एवञ्च उपदिष्टते इति चत्वारि पदानि अध्याह्रियन्ते तदा सामान्यतः सूत्रार्थो भवति यत् यत्र गुणवृद्धि विधीयते तत्र एकः इति षष्ठ्यन्तं पदम् उपदिष्टते। तर्हि यत्र उच्यते यत् एकः इति तत्र नाम षष्ठ्यन्तमेव तत्र स्वीकर्तव्यं, कथं षष्ठ्यन्तानुकरणं प्रथमान्तं तत्र स्वीक्रियते। तर्हि अध्याहृतं यत् पदं वर्तते तेन साकमस्य सामानाधिकरण्यानुरोधात् तत्र षष्ठ्यन्तानुकरणं प्रथमान्तं स्वीकृतं वर्तते। एवञ्च मास्तु षष्ठ्यन्तं प्रथमान्तमेव स्वीक्रियते तदा सार्धातुकार्धातुके इत्यत्र अङ्गस्य इत्यनेन साकं तस्य सामानाधिकरण्येन अन्वयः भविष्यति। अतः तत्र षष्ठ्यन्तमपि स्वीकृतं वर्तते। अतः प्रतिफलति यत् एकः इति षष्ठ्यन्तानुकरणं प्रथमान्तं पदं वर्तते। मूलशब्दः एकस्य इति शब्दः वर्तते। अस्मात् अयं शब्दः नाम अनुकार्यस्य स्वरूपबोधकः वर्तते, स्वरूपपरः वर्तते, यथा नपुंसकलिङ्गे विद्यमानः वर्तते। अतः अस्मात् सुआगच्छति तस्य लुक् भवति समो नपुंसकात् इत्यनेन सूत्रेण इति। तदा अत्र सन्तस्य च धातुः इत्यनेन सूत्रेण तत् दीर्घो न भवति इति। एवञ्च तदा सूत्रार्थो भवति यत्र गुणवृद्धि विधीयते तत्र एकः इति षष्ठ्यन्तं पदम् उपदिष्टते। तदा समन्वयः क्रियते यत्र यथा मिरेर्गुणः इत्यत्र गुणस्य विधानं वर्तते। अतः अत्र एकः इति षष्ठ्यन्तं पदम् उपतिष्ठते। अत्र नाम सामानाधिकरण्येन अस्य अन्वयः भवितुं न शक्यते। अतः वैयधिकरण्येन नाम अवयवावयविभावेन तत्र सम्बन्धः क्रियते। तर्हि मिदधातोरवयवः एक तस्य स्थाने गुणादेशो भवति इति तत्र सूत्रार्थो भविष्यति। एवञ्च मृजेर्वृद्धि तत्र वृद्धेः विधानं वर्तते, तत्रापि एकः इति गच्छति, तत्रापि वैयधिकरण्येन अन्वयः भविष्यति। तर्हि मृजेरिको गुणवृद्धिः स्यात् इति तत्र सूत्रार्थो भविष्यति। परम् एतादृशे अर्थे स्वीकारे दोषः वर्तते, यतोहि तिरादि नाम एवञ्च दिवौत् इत्यत्रापि तिरादि नाम इत्यत्र अरूप गुणस्य विधानं वर्तते, एवञ्च दिवौत् इत्यत्र औरूप वृद्धेः विधानं वर्तते। अतः अत्रापि एकः पदस्य उपस्थितिः भविष्यति। तर्हि तिरादीनाम् इत्यत्रापि इगन्त तदादि न मिलिष्यति। अतः तिरादि सम्बन्धी
सम्बन्धिना एकः स्थाने आ इति नाम आरूपगुणः स्यात् इति तत् सूत्रार्थो भविष्यति। तदा इदं शब्दस्य इकारस्य स्थाने आरूपगुणादेशस्य आपत्तिः वर्तते। एवञ्च इष्टं यद् वर्तते यत् अन्त्यस्य स्थाने स्यात् तत्तु न भविष्यति, अतः दोषः वर्तते। एवञ्च दिवौ इत्यत्रापि द उत्तरवर्ति इकारस्य स्थाने तत्र अवतादेशापत्तिः वर्तते, वकारस्य स्थाने अनापत्तिः वर्तते। अतः अस्माभिः अस्मिन् इको गुणवृद्धि इति सूत्रे वृद्धिरादेश एवञ्च अधीनगुणः इत्याभ्यां सूत्राभ्यां गुण एवञ्च वृद्धिपदस्य तत् अनुवृत्तिः क्रियते। एवञ्च नियमः वर्तते यत् संज्ञासूत्रात् अनुवर्तमानं पदं स्वरूपपरं भवति। एवञ्च अतः स्वरूपपरतया एवञ्च अनुवर्तमान संज्ञासूत्रात् अनुवर्तमानं संज्ञापदं स्वरूपपरं भवति, संज्ञापरं न भवति इति। संज्ञासूत्रे वृद्धिरादेश सूत्रे वृद्धिपदं संज्ञापदं वर्तते, स्वरूपपरम् अधीनगुणः इत्यत्रापि अनुवर्तमानमपि तत्र स्वरूपपरं भवति, संज्ञापरं न भवति। अनुपदं स्वरूपपरं भवति इति तत्र नियमः वर्तते। तदा अत्र अनुवृत्तिः भवति एवञ्च तृतीयान्ततया उत पञ्चम्यन्ततया तस्य विपरिणामः क्रियते। तदा किं सूत्रपठितस्य नाम अनुवर्तमानस्य तदा गुणपदेन यत्र गुणस्य विधानं वर्तते एवञ्च वृद्धिपदेन तदुत्तर तृतीया विभक्ति आमां विपरिणामं तत् प्रथमान्तम् आम् तत्र योजना विभक्त्यन्तरं विभक्तेः विपरिणामः क्रियते। गुणेन हाँ एवञ्च गुणात् गुणः एवञ्च वृद्धेः वृद्धि इत्यपि भविष्यति। नाम यत्र गुणपदमुच्चार्य गुणेन गुणः आं वृद्ध्या वृद्धि लेब् लोपे कर्मण्यधिकरणे इत्यनेन पंचमी भविष्यति इति। आम् परन्तु पदस्य गुणः किमर्थम् अनुवर्तनं क्रियते? यद् विभक्त्यन्तरमपि स्यात् अर्थान्तरमपि स्यात् अनुवृत्तेः तात्पर्यम् इदमेव विभक्त्यन्तरम् अर्थान्तरम् अन्यथा अनुवृत्तिः का आवश्यकता? तर्हि पदं तत्र अनुवर्तनं भवति। तत्र प्रकृत्यादिभ्याः संख्यानं सूत्रेण तत्र तृतीयायाः अर्थः सम्बन्धः तस्मात् गुणपदं प्रयोज्यः तर्हि उच्चार्यपदस्य अध्याहारं कृत्वा तदनन्तरं लेब्लोपे इत्यस्य कल्पना कर्तव्या। यदि अनुवृत्तिः अस्ति तर्हि अनुवर्तमाने पदे कः अर्थः अनुवर्तमानस्य कर्तव्यः, काचित् विभक्तिः आनीया तत् सर्वं स्वतन्त्रं भवति, ज्ञातं न वा? यथा अर्थोत्पदस्य अनुवर्तनं क्रियते अर्थान्तरं क्रियते, अत्रापि विभक्त्यन्तरे क्रियते, अतएव अनुवृत्तिः। तदा तृतीयान्ततया विपरिणामः भविष्यति। एवञ्च गुणपदप्रयोज्यः गुणपदप्रयोज्य गुणस्य यत्र विधानं वर्तते तत्र एकादशष्टन्तं विधीयते। एवञ वृद्धिपदप्रयोज्यः वृद्धि विधीयते, तत्र एकादशष्टन्तं पदम् उपतिष्ठति इति सूत्रार्थो भविष्यति। तदा तिरादि नाम इत्यत्र आरूपगुणस्य तु विधानं वर्तते, परन्तु गुणपदप्रयोज्य गुणस्य विधानं नास्ति, अपितु अपदप्रयोज्य गुणस्य विधानं वर्तते। एवञ्च दिवौ इत्यत्रापि औरूपायाः वृद्धेः विधानं तु वर्तते, परन्तु औत्पदप्रयोज्यायाः वृद्धेः विधानं वर्तते। नाम वृद्धिपदप्रयोज्या वृद्ध्याः विधानं नास्ति इति तत्र दोषः नास्ति। परन्तु अत्र आशंका भवति यत्र श्रीमद्भिः उक्तं यत्र संज्ञा नाम अत्र उक्तं यत् संज्ञासूत्रात् अनुवर्तमानं संज्ञापदं स्वरूपपरं भवति इति। हाँ सार्वत्रिकः नास्ति। संज्ञासूत्रात् अनुवर्तमानं पदं संज्ञापरमपि स्यात्। हाँ संज्ञापदं तर्हि संज्ञापरमेव तत्र का वाचनं तदेव वच्मि। तर्हि उच्यते यदि सार्वत्रिकत्वं स्वीक्रियते तदा बहुगणवतुर संख्या इत्यस्मात् सूत्रस्य संख्या इति संज्ञापदस्य दति च उत श्नान्ता षट् इत्यत्र अनुवृत्ति गच्छति, नाम संज्ञापदस्य अनुवृत्ति वर्तते। अतः तत्रापि स्वरूपपरा संज्ञासूत्रे अनुवर्तमानं पदं संज्ञापदं किन्तु संज्ञासूत्रात् परिभाषासूत्रे अनुवर्तमानं पदं स्वरूपपरम्। आमाम् अग्रे आगच्छति।
तर्हि नियमे संकोचः भविष्यति अग्रे तर्हि पूर्वपक्षः तर्हि बहुगणवतु संख्या इत्यस्मात् सूत्रात् संख्या इति संज्ञापदस्य अनुवृत्तिः गच्छति दति च एवं च षडान्ता सट् इत्यत्र तत्रापि संज्ञासूत्रात् अनुवर्तमानं संज्ञापदं वर्तते स्वरूपपरकत्वापत्ति तत् दोषः वर्तते। अतः उच्यते यत् संज्ञाशास्त्रातिरिक्त शास्त्रे यत् संज्ञापदं गच्छति तत्र स्वरूपपरं भवति। अत्र तु संज्ञाशास्त्रात् नाम बहुगणवतु संख्या इति संज्ञाशास्त्रं वर्तते अस्मादेव संज्ञाशास्त्रादेव तत्र षडान्तासट् एवं दति च इति संज्ञाशास्त्रे एव संज्ञापदस्य निवृत्तिः वर्तते। अतः तत्र स्वरूपपरं न भविष्यति अपितु संज्ञिपरं भविष्यति। परन्तु अत्र तु संज्ञापरं भविष्यति। परम् एतादृशेऽपि दोषः वर्तते। कथमिति चेत् यतोहि सुप्तिगन्तं पदम् इति संज्ञासूत्रं वर्तते अस्मात् सूत्रात् स्वादिष्टसर्वनाम स्थाने आमं तदेव दोष तथैव सः अपि दोषः वर्तते तद्वत् अयमपि दोषः वर्तते। सुप्तिगन्तं पदम् इत्यस्मात् संज्ञापरम् अभी संज्ञापरमेव अस्ति तर्हि तत् कथं संगच्छति इति तत्र उच्यते यत् तत्र उच्यते यत् यस्मात् तदनुवर्तते तदीय विधेयतावच्छेदक धर्मेतर धर्मावच्छिन्न विधेयता प्रयोजके संज्ञाशास्त्रे संज्ञिपरं भवति इति संज्ञापदम् अनुवर्तमानं संज्ञापदं संज्ञिपरं भवति। तर्हि यस्मात् तदनुवर्तते रीत्या नाम यस्मात् संज्ञासूत्रात् यथा सुप्तिगन्तं पदम् अस्मात् संज्ञापदं पदमिति अनुवर्तते सारिष्यनाम इत्यत्र तर्हि तदीय विधेयतावच्छेदकं वर्तते पदत्वमिति तर्हि इतर धर्मावच्छिन्न विधेयता प्रयोजक सारिष्यनाम स्थाने इत्यत्र अभी तो पदमेव पदत्वावच्छिन्नम् एव विधीयते अतः तत्र संज्ञिपरं न भविष्यति स्वरूपपरं भविष्यति। एवञ्च बहुगणवतु संख्या इत्यत्र तत्र यस्मात् तदनुवर्तते बहुगणवतु संख्या इत्यस्मात् सूत्रात् अनुवर्तते तदीय विधेयतावच्छेदकं वर्तते संख्यात्वं तद् एतद् वर्तते षट् संज्ञात्वम् उत षट्त्वम् अतः तद्धर्मावच्छिन्न विधेयता प्रयोजके शास्त्रे तु संज्ञिपरं भविष्यति तद् नास्ति दोषः। परम् एतादृशे नियमे स्वीकारे अत्र दोषः वर्तते यतोहि अत्र किमस्ति वृद्धिरादेश एवं च आदिगुणः आभ्यां सूत्राभ्यां तत्र गुणपदस्य एवं च वृद्धि इति संज्ञापदस्य अनुवृत्तिः अत्र वर्तते तदीय विधेयतावच्छेदकं वर्तते गुणत्वं तर्हि एतद् अत्र वर्तते एक पदत्वम् उत एकत्वं नाम अत्र एकः पदस्य उपस्थितिः भवति तर्हि एकपदत्वम् इति तत्र तद् इतरेव अवच्छेदको धर्मः वर्तते तद् धर्मावच्छिन्न विधेयता आपत्ति वर्तते स्वरूपं न भविष्यति। अतः अत्र उच्यते यत्र नाम अस्मिन् सूत्रे गुणवृद्धि पदस्य आवश्यकता नास्ति इति तत्र आमां नवीनैः तत्र उक्तम् तत्र लक्षणा क्रियते तदा अनुवृत्तेः आवश्यकता नास्ति अपि तु सूत्रोपात्तं यद् गुणवृद्धिपदं वर्तते तस्यैव लक्षणा क्रियते। कुत्र लक्षणा क्रियते इति चेत् तर्हि गुणपदस्य अध्ययनिष्ठ विधेयता प्रयोजके गुणपदे लक्षणा क्रियते एवञ्च वृद्धिपदस्य नाम संज्ञिपरं भविष्यत्येव तदा किमर्थं तत्र तर्हि लक्षणा क्रियते